Hari Om, Radhe Krishna, chanting the 14th chapter of Srimad Bhagavad Gita. Atha Chaturdashodhyayah Shri Bhagavanuvacha Param Bhuyah Pravakshyami Jnananam Jnanamuttamam Yajñātvā Munayah Sarve Param Siddhimito Gataha Idam jnanamupāshritya mama sardhamyamāgataha sargepi nopajayante pralayena vyathanti cha mama yo nirmahad brahma tasmin garbham dadhamyaham Sambhavah sarva bhutanam tatho bhavati bharata sarvayo nishu kaunteya murtayah sambhavanti yaha tasam brahma mahad yonihi aham bija pradha pita sattvam rajastamaiti gunah prakriti sambhavaha nibadhanti mahabhaho dehe dehinamavyayam tatra sattvam nirmalatvat prakashakamanāmayam sukha sangena badnati jnana sangena chanagha Rajo raghatmakam vidhi Trishna sanga samudbhavam Tannibhadnati kaunteya Karma sangena dehinam Tamastvajnanajam vidhi Mohanam sarvadehinam Pramadhalasya nidra bihi Tannibhadnati bharata Sattvam sukhe sanjayati Rajah karmani bharata Jnanamavritya tu tamaha Pramade sanjayatyuta Rajastamascha Sattvam bhavati bharata Rajah sattvam tamaschaiva tamah sattvam rajastatha sarvadvareshu dehesmin prakashamupajayate jnanam yada tada vidyat vivruddham sattvamityuta lobha pravrittirarambah Karmanāmashamhaspruha Rajasyetani jayante Vivruddhe bharatarishabha. Hari Om, Radhe Krishna. Hari Om, Radhe Krishna. 14th chapter Bhagavad Gita, chanting the slokas from 13 to 27. 14th chapter of the Bhagavad Gita, chanting the slokas from 13th to 27. Aprakasho pravrittischa pramadho mohayevacha tamas etani jayante vivruddhe kuru nandana yada sattve pravriddhetu Pralayam yati dehabrit tadotamavidham lokan amalan pratipadhyate rajasi pralayam gatva karma sangishu jayate tatha pralīnasthamasi mūdayo nishu jayate Karmanah sukritasyahuhu Satvikam nirmalam phalam Rajasastu phalam dukkham Ajnanam tamasah phalam
सत्त्वात् संजायते ज्ञानं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्थाः अधौ गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यथा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान् अतीत्यत्रीन् देही देहसमुद्भवान् जन्ममृत्युजरा दुःखैः विमुक्तो मृतमश्नुते जन्ममृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच क्लैर्लिङ्गैस्त्रीन् गुणानेतान् अथीतो भवति प्रभो किमाचारः कथं चेतान् स्त्रीन् गुणानतिवर्तते स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेवाच पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठन्ति नेङ्गते समदुःखः सुखः स्वस्थः समलोष्ठाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरि ओं राधे कृष्ण। हरि ओं राधे कृष्ण। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चूर्ध्वं प्रसृतास्तस्य शाखाः अधश्चूर्ध्वं प्रसृतास्तस्य शाखाः गुणः प्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चाधिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा
ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहा जितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्छाप्युत्क्रामतीश्वरः गृहीत्वैत्थानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते. हरि ओम राधे कृष्णा. हरि ओम राधे कृष्णा. Chanting the slokas from 10 to 20th of the 15th chapter, from the verse 10 till 20th verse of the 15th chapter. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यथन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यथन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यथादित्यगतं तेजः जगद्भासयतेऽखिलं यच्छन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकं घामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैः अहमेव वेद्यः वेदान्तकृत् वेदविदेव चाहं द्वाविमौ पुरुषौ लोके शरश्चाक्षर एव च शरश्चाक्षर एव च शरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमम् स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत. ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः. हरि ओम राधे कृष्णा.
Hari Om, Radhe Krishna, chanting the slokas from 1 to 12 of the 16th chapter of Srimad Bhagavad Gita. अतः षोडशोऽध्यायः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं धमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्धवं ह्रीरचापलं तेजः क्षमाधृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुषमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं दैवीं सम्पद्विमोक्षाय निबन्धायासुरीं मता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमधान्विताः मोहाद् गृहीत्वा सद्ग्राहात् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् हरि ओम राधे कृष्णा. Hari Om, Radhe Krishna, chanting the verses from 13th to 24th of the 16th chapter of Srimad Bhagavad Gita, 13th verse onwards. Idhamadhyamaya labdham imam prapsye manoratham idamastidhamapi me bhavishyati punardhanam asau maya hatah shatruhu हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च
आत्मसम्भाविताः स्तब्धाः धनमानमधान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपां यजसमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरि ओं, राधे कृष्ण।